श्री श्रीनिवास वर ब्रह्मणे राजा ऋग्यजुस्सामाधर्मण सकलमेनाध्यायिनी भार्गवस्यमन आत्मवान उर्मवेन्द्रमञ्जारुहेय प्रवरान्विता भार्गवसगोत्रोद्भवीं सर्वालङ्कारमतीं सर्वाङ्गना सम्मोहन संसीवितपादारविन्दां श्रीमहाविष्णोः वक्षस्थलनिवासिनीं भयोनिजां भृगो संकल्पतनयाम् उत्तरफल्गुनी नक्षत्रे कन्यारासौ जातायां श्रीदेवी नाम्नीमिमां कन्यां दास्यामि ऋग्यजुस्सामाधर्मण सकलमेनाध्यायिनीं काश्यपावत्सारणी ध्रुवत्रयारुहेय प्रवरान्विता काश्यपसगोत्रोद्भवीं सर्वालङ्कारवतीं सर्वाङ्गना सम्मोहन संसेवितपादारविन्दां श्रीमहाविष्णोः अत्यंत मनोहरीं अत्यंत सौंदर्यवतीं बहु श्यामलांगीं कश्यप प्रजापतेः संकल्पतनयां रेवती नक्षत्रे मीनरासौ जातायां श्री भूदेवी नाम्नीमिमां कन्यां दास्यामि कन्यां कनकसम्पन्नां कनकाभरणीयुतां दास्यामि हिरण्यं पिण्डेय
पूर्वा प्रथमध्यां हस्तिनादप्रमोहिनीं श्रियं देवीमुपह्वये श्रीर्मा देवीर्जुषतां कांसोऽस्मितां हिरण्यप्राकारामार्द्रां तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां त्वामिहोपह्वये श्रियं चन्द्रां प्रभासा यशसा ज्वलन्तीं श्रियं लोके देवयश्चामुदारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीरूपेण स्यतां त्वां वृणे आदित्यवर्णेन तसोऽभिजातो वनस्पतिस्तव वृक्षोऽधबिल्वः तस्य फलानि तमसानुदन्तु मायाश्च बाह्या लक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिनासः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे शुद्धिमासादरां ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वान् निर्णुत मे गृहात् गन्धद्वारान् दुरादर्शान् नित्यपुष्टान् करीषिणीम् ईश्वरीयो सर्वभूतानां तामिहोपह्वये श्रियं मनसः काममाभूतिं राजः सत्यमसीमहि पशूनां रूपमन्नस्य महि श्रीश्रयतां यशः तद्दमेन प्रजा भूता मयि सम्भवकर्तमा श्रियं नाशय मे कुले मातरं पद्ममालिनीम् आपसृजन्तु स्निग्धानि जिह्लीनवस मे गृहे निजदेवीं मातरं श्रियं वासय मे कुले पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आर्द्रां पुष्करिणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो तां महामहजातवेदो लक्ष्मीमरणकारिणीं यस्यां हिरण्यं प्रभूतङ्गालोकदास्योऽस्मान् विज्ञेयं गुरुजानहं महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात्।